अस्मत्श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीम् अस्माकं सन्निकर्षविषये कक्षा प्रचलति स्म। तद्विषये इदानीम् अभावप्रत्यक्षविषये किञ्चित् अस्माकं चिन्तनम् इदानीं सम्यक् भवति इति तदेव इदानीं स्वीकृतम्। अभावप्रत्यक्षे योग्य अनुपलब्धिः कारणम्। अभावस्य प्रत्यक्षं कथं भवति इत्युक्ते तस्य योग्य अनुपलब्धिः कारणम्। योग्यप्रतियोगिनः अनुपलब्धिः एव अभावप्रत्यक्षे कारणम्। तथा हि भूतलादौ घटादिज्ञाने जाते घटाभावादिकं न ज्ञायते। यदि भूतले अस्माभिः घटं दृश्यते चेत् भूतलं घटाभावादिति ज्ञानं न भवति खलु, अस्माकं प्रत्यक्षं न भवति। यावत्पर्यन्तं भूतले घटः प्रत्यक्षं भवति तावत्पर्यन्तं भूतले घटाभावः न प्रत्यक्षं भवति। तेन अभाव उपलम्भे प्रतियोगी उपलम्भाभावः कारणम्। तेन किं लभ्यते अस्माकम् अभाव उपलम्बे अभावप्रत्यक्षार्थं प्रतियोगी उपलम्ब अभावः कारणं। प्रतियोगी इत्युक्ते यस्य अभावः स तस्य प्रतियोगी भवति खलु। यदि घटाभावः इत्युक्ते घटः प्रतियोगी भवति, पटाभावः इत्युक्ते पटः प्रतियोगी भवति खलु। तादृशप्रतियोगिनः उपलम्भ अभावः प्रत्यक्षाभावः। यदि घटाभाव प्रत्यक्षं स्यादिति वयं चिन्तयामः चेत् तदा घटप्रत्यक्षाभावः तत्र कारणं भवति। अभाव उपलम्बम् अभावप्रत्यक्षे प्रतियोगी इत्युक्ते घटः इति। घटाभावे घटाभावप्रत्यक्षार्थं प्रतियोगी इत्युक्ते घटस्य उपलम्भाभावः प्रत्यक्षाभावः एव कारणं भवति। तत्र योग्यतापि अपेक्ष्यता। केवलं घटप्रत्यक्षाभावः इत्येव नास्ति, योग्यतापि अपेक्ष्यता। योग्यता इत्युक्ते किं भवति? सा च प्रतियोगिसत्त्वप्रसञ्जनप्रसञ्जितप्रतियोगिकत्वरूपा भवति। तदैव योग्यता पदार्थः किं? प्रतियोगिसत्त्वप्रसञ्जन। प्रतियोगी इत्युक्ते घटः, तस्य सत्त्वम् इत्युक्ते तस्य सत्ता, तस्य प्रसञ्जनं घटस्य सत्तायाः आरोपः। यदि अत्र घटः स्यात् इति आरोपः इत्याकारकः। तेन आरोपेण प्रसञ्जितप्रतियोगिकः आरोपितप्रतियोगी तर्हि उपलभ्येत इति तर्कः भवति खलु। यदि घटः व्याप्यारोपेण व्यापकारोपः तर्कः इति अस्माभिः पठितमेव अस्ति। अतः यदि अत्र घटः स्यात् तदा तेन अस्माभिः तर्हि उपलभ्येत। घटः अस्ति चेत् घटः तत्र भवेत् खलु इति। तदा तादृशरूपः। तदर्थश्च प्रतियोगिनः घटादेः सत्त्वप्रसक्त्या प्रसञ्जित उपलम्भरूपः प्रतियोगी यस्य सः अभावप्रत्यक्षे हेतुः। अभावप्रत्यक्षे कारणं किं भवति? प्रतियोगिनः घटादेः। यदि प्रतियोगी वर्तते तादृशघटस्य सत्त्वप्रसक्त्या तस्य सत्त्वात् प्रसञ्जित उपलम्भरूपः। प्रसञ्जित उपलम्भरूपः इत्युक्ते तस्य प्रत्यक्षरूपः प्रतियोगी यस्य सः अभावप्रत्यक्षे हेतुः। यदा प्रतियोगी घटः वर्तते चेत् घटप्रत्यक्ष अभावः एव उपलम्बरूपः प्रतियोगी। उपलम्बरूपः प्रतियोगी इत्युक्ते प्रत्यक्षरूपस्य प्रतियोगी इत्युक्ते प्रत्यक्षाभावः। तदेव कारणं भवति इति तत्र स्वीकृतम् अस्ति। तदा हि यत्र आलोकसंयोगादिकं वर्तते तत्र यद्यत्र घटः स्यात् तर्हि उपलभ्येत इति आपादयितुं शक्यते। यदि अत्र घटः स्यात् तर्हि उपलभ्येत इति वयं वदामः। कुत्र वदामः? दिने यत्र प्रकाशः वर्तते तत्रैव खलु वयं वक्तुं शक्नुमः। यदि आलोकः एव नास्ति, तत्र आलोकः एव नास्ति, अन्धकारे वयं वक्तुं शक्नुमः वा यद्यत्र घटः स्यात् तर्हि उपलभ्येत इति? चाक्षुषप्रत्यक्षविषये, वाचप्रत्यक्ष स्पर्शप्रत्यक्षविषये तु
यदि स्पृष्ट्वा वक्तुं शक्यते, अन्धकारेपि वक्तुं शक्यते। चाक्षुषप्रत्यक्षविषये तु यदि आलोकसंयोगादिकं न वर्तते चेत् वयं वक्तुं शक्नुमः वा यद्यत्र घटः स्यात् तर्हि उपलभ्येत इति न भवति खलु। अतः तत्र घटाभावादिप्रत्यक्षं भवति, अन्धकारे तु न आपादयितुं शक्यते। अन्धकारे तु यद्यत्र घटः स्यात् तर्हि उपलभ्येत इति अस्माभिः आपादयितुं शक्यते वा। अन्धकारे घटस्यापि न प्रत्यक्षः भवति, घटाभावस्यापि न प्रत्यक्षः भवति। चाक्षुषप्रत्यक्षं न भवति, त्वाचप्रत्यक्षं तु भवितुम् अर्हत्येव इति उच्यते। तेन घटाभावादेः अन्धकारे न चाक्षुषप्रत्यक्षं, स्पार्शनप्रत्यक्षं तु भवत्येव। स्पृष्ट्वा तु वयं वक्तुं शक्नुमः, अन्धकारेपि घटः अस्ति वा, तत्र गत्वा स्पृष्ट्वा वयं वक्तुं शक्नुमः घटः अस्ति वा न वा इति वक्तुं शक्यते। किन्तु अन्धकारे चक्षुषा घटः अस्ति वा न वा इति वक्तुं शक्यते वा, न शक्यते खलु। अतः चाक्षुषप्रत्यक्षं न, किन्तु स्पार्शनप्रत्यक्षं तु भवत्येव। आलोकसंयोगं विनापि स्पार्शनप्रत्यक्षस्य आपादयितुं शक्यत्वात्। यत्र यत्र इत्युक्ते स्पार्शनप्रत्यक्षविषये आलोकसंयोगं विनापि, यदि प्रकाशः नास्ति चेदपि, आलोकसंयोगः नास्ति चेदपि स्पार्शनप्रत्यक्षस्य आपादयितुं शक्यत्वात्। स्पार्शनप्रत्यक्षे वक्तुं शक्यते, यदि अत्र घटः स्यात् तर्हि उपलभ्येत इति वक्तुं शक्नुमः। गुरुत्वादिकं यदयोग्यं तदभावस्तु न प्रत्यक्षः, तत्र गुरुत्वादिप्रत्यक्षस्य आपादयितुम् अशक्यत्वात्। गुरुत्व आदिकम् इत्युक्तम्। आदिशब्देन तत्र धर्मः अधर्मः भावनाख्यसंस्कारः अपि स्वीकृतः। ते सर्वेपि अतीन्द्रियाः भवन्ति, तेषां प्रत्यक्षं तु न भवति। यदि तेषामेव प्रत्यक्षं न भवति, तेषाम् अभावस्य प्रत्यक्षः कथं भवति। अतः गुरुत्वादिकं यद् अयोग्यं, प्रत्यक्षार्थम् अयोग्यं, तदभावस्तु न प्रत्यक्षः। यदि स्वयं प्रत्यक्षस्य अयोग्यः, तस्य अभावस्य प्रत्यक्षं तु तत्र न भवति इति उक्तम्। तत्र गुरुत्वादिप्रत्यक्षस्य आपादयितुम् अशक्यत्वात्। तदेव उक्तम्, अतीन्द्रियपदार्थस्य अभावोऽपि न भवति प्रत्यक्षः। यदा भावः अपि न प्रत्यक्षः भवति, तत्र तदेव अभावः अपि न प्रत्यक्षः भवति। गुरुत्वादिकम् इत्युक्ते गुरुत्वं, धर्मः अधर्मः, पिशाचः इति ये प्रत्यक्ष अयोग्याः अतीन्द्रियाः पदार्थाः वर्तन्ते, तेषाम् अभावोऽपि प्रत्यक्षः न भवन्ति, न प्रत्यक्षः न भवति। तदा यतः तत्र गुरुत्वादिप्रत्यक्षस्य यदि घटे गुरुत्वं स्यात् उपलभ्येत इति वक्तुं शक्नुमः वा। घटे रूपं स्यात् उपलभ्येत इति वक्तुं शक्नुमः, घटे गुरुत्वं स्यात् उपलभ्येत इति वक्तुं शक्नुमः वा, न शक्यते खलु। गुरुत्वस्य सर्वदा तुलया अनुमेयत्वमेव। यदि तुलां कुर्मः चेदेव तत्र अनुमेयमेव भवति, किन्तु प्रत्यक्षं तु न भवति। एवं धर्माधर्मावपि न प्रत्यक्षयोग्यम्। अतः यदि मयि धर्मः स्यात् तर्हि उपलभ्येत इति आपादनमपि न भवति। यदि वयं वदामः यदि मयि धर्मः स्यात् तर्हि उपलभ्येत इति वदामः चेत् किञ्चित् भवति वा, उपलभ्येत वा, एवं न उपलभ्यते। यतः धर्मः अधर्मः च अतीन्द्रियः भवति। अतीन्द्रियस्य प्रत्यक्षः यदा न भवति, तदा तस्य अभावः अपि प्रत्यक्षः न भवति। किन्तु सुखादिफलात्मकलिङ्गेन धर्मः अनुमेयः भवति, तदैव अधर्मः अपि इति तत्र उक्तम् अस्ति। तदा वायो रूपाभावः इति वदामः, अत्र आपादयितुं शक्यते। यदि वायोः रूपम् अस्ति चेत् तर्हि इदानीम् उपलभ्येत इति वक्तुं शक्यते। तत्र तदैव पाषाणे सौरभाभावः तत्रापि वक्तुं शक्यते। यदि पाषाणे सौरभः अस्ति चेत् तर्हि उपलभ्येत इति वक्तुं शक्यते। गुडे तिक्ताभावः, यदा वायोः रूपाभावः स्पार्शनप्रत्यक्षेन भवति, त्वचा भवति, तदा पाषाणे सौरभाभावः गन्धः इत्युक्ते घ्राणेन्द्रियेण भवति। गुडे तिक्ताभावः, यदि गुडे तिक्तं नास्ति इति वदामि चेत् रसनीया भवति। श्रोत्रे शब्दाभावः, श्रोत्रे यदि शब्दः न अभावः इति वक्तुं शक्यते श्रोत्रेन्द्रियेण। आत्मनि सुखाभावः,
यदि मनसा आत्मनि सुखाभावः सुखम् अस्ति वा न वा यदि आत्मनि सुखम् अस्ति चेत् तर्हि उपलभ्येत इति वक्तुं शक्नुमः वयम् एवम् आदयः तत्तदिन्द्रियैः गृह्यन्ते एतद् यत्र यत्र घ्राणेन्द्रियैः वा रसनेन्द्रियैः वा श्रोत्रेन्द्रियैः वा मनसा वा एवं इन्द्रियेण वायौ रूपाभावः चक्षुषा अपि गृह्यते रूपाभावः यतः वायौ रूपं नास्ति रूपाभावः अपि चक्षुषा अपि गृह्यते एवमादयः तत्तदिन्द्रियैः गृह्यन्ते तत्तत् प्रत्यक्षस्य आपादयितुं शक्यत्वात् तत्तत् प्रत्यक्षस्य आपादयितुं शक्यत्वात् तत्र तत्तदिन्द्रियैः एवं सर्वमपि गृह्यतुं शक्यते यत्र प्रत्यक्षं भवति चेत् वायोः त्वाच प्रत्यक्षं त्वचः भवति खलु यत्र प्रत्यक्षं भवति चेत् तत्र अभावः अपि वयम् आपादयितुं शक्यत्वात् संसर्गाभावप्रत्यक्षे प्रतियोगिनः योग्यता यदि संसर्गाभावम् इत्युक्ते अस्माभिः पठितमेव अत्यन्ताभावः वा प्रागभावः वा प्रध्वंसाभावः वा संसर्गाभावे भवति संसर्गाभावे त्रिविधः संसर्गाभावस्त्रिविधः इत्युक्तमेव आसीत् अतः संसर्गाभावप्रत्यक्षे तादृश अभावप्रत्यक्षे प्रतियोगिनः योग्यता तत्र वर्तते तस्य प्रतियोगी कः भवति तदपि योग्य प्रतियोगी वा न वा इति तत्र वयं चिन्तयामः अतः प्रतियोगिनः योग्यता तत्र आवश्यकं भवति संसर्गाभावे किन्तु अन्योन्याभावप्रत्यक्षे तु अधिकरणयोग्यता अपेक्षिता अन्योन्याभावे तु यदि स्तम्भः अस्ति चेत् वयं वदामः अयं स्तम्भः न पिशाचः इति वक्तुं शक्नुमः एवमेव अतः स्तम्भादौ पिशाचादिभेदोऽपि चक्षुषा गृह्यते एव स्तम्भं दृष्ट्वा वयं वदामः स्तम्भः एव न पिशाचः इति वक्तुं शक्नुमः वयम् एवं गृह्यते एव तदनन्तरम् एवं प्रत्यक्षं लौकिक अलौकिकभेदेन द्विविधं तदन्यत् लौकिकप्रत्यक्षे अलौकिकप्रत्यक्षे तत्र लौकिकप्रत्यक्षे षोडा सन्निकर्षः वर्णितः षोडा इत्युक्ते षड्विधः सन्निकर्षः इदानीम् अस्माभिः दृष्टम् आसीत् तदनन्तरम् अलौकिकप्रत्यक्षविषये ग्रन्थकारेण उच्यते एव येन केनापि इन्द्रियेण अस्यैव अत्र विवरणम् अस्ति येन केनापि इन्द्रियेण यः प्रतियोगी प्रत्यक्षयोग्यः तस्यैव प्रागभावस्य प्रध्वंसाभावस्य अत्यन्ताभावस्य च प्रत्यक्षः भवति येन केनापि इन्द्रियेण स इन्द्रियैः तदा यदि प्रतियोगी प्रत्यक्षयोग्यः भवति चेदेव तदैव तस्यैव प्रागभावः वा प्रध्वंसाभावः वा अत्यन्ताभावः वा तेषां प्रत्यक्षः भवति यदा इन्द्रिय अगोचरः इन्द्रियैः गोचरः न भवति प्रत्यक्षं न भवति तदीय संसर्गाभावस्य कदापि न प्रत्यक्षं यदि संसर्गाभावे इन्द्रियगोचरः एव न भवति चेत् तत्र प्रत्यक्षः एव न भवति गुरुत्वादिकम् इदानीं दृष्टमेव खलु गुरुत्वं वा धर्मः वा अधर्मः वा भावना वा तत्र यदा गुरुत्वादिकं न प्रत्यक्षम् इत्युक्तं खलु तदैव अस्माकं तदीय संसर्गाभावस्य अन्योन्यम् इन्द्रिय अगोचरः तदीय संसर्गाभावस्य कदापि न प्रत्यक्षं भवति अन्योन्याभावः प्रत्यक्षे अधिकरणे कारणम् अधिकरणमेव तत्र कारणं भवति स्तम्भः पिशाचो न इत्यत्र स्तम्भात्मके अधिकरणं स्तम्भरूपं भवति तत्र प्रत्यक्ष अयोग्यस्यापि पिशाचस्य प्रत्यक्षयोग्यता वर्तते वा इत्युक्ते नास्ति पिशाचस्य प्रत्यक्ष अयोग्यता एव वर्तते किन्तु अधिकरणस्तम्भस्य प्रत्यक्षयोग्यता वर्तते खलु अतः अन्योन्याभावे पिशाचत्वावच्छिन्न प्रतियोगिताकत्वात्मक योग्यता विशिष्टत्वात् योग्यताधिकरण वृत्तित्वात्मक योग्यता विशिष्टत्वात् चाक्षुष प्रत्यक्षः भवति अत्र पिशाचः नास्ति स्तम्भे इति वक्तुं शक्नुमः एव यद्यपि पिशाचः प्रत्यक्षयोग्यः नास्ति तदापि स्तम्भः तदधिकरणम् अन्योन्याभावे भेदभावे स्तम्भो अयं स्तम्भः पिशाचो न इति भेदः यदा वर्णयितुं शक्यते तादृश अन्योन्याभावे यदि अधिकरणे प्रत्यक्षयोग्यता अस्ति चेत् अत्रापि अभावस्य प्रत्यक्षयोग्यता भवत्येव इति ग्रन्थकारेण उक्तं धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् धन्यवादाः।